ओम श्री गुरुभ्यो नमः। सबाह्याभ्यन्तरमजमात्मानं प्रतिपत्तुमशक्नुवन् अविद्यया दीनमात्मानं मन्यमानः जातोऽहं जाते ब्रह्मनिवर्ते तदुपासनाश्रितः सन् ब्रह्म प्रतिपत्से इत्येवं प्रतिपन्नः कृपणो भवति यस्मात् सबाह्य अभ्यन्तरम् अजम् आत्मानं प्रतिपत्तुम् अशक्नुवन् अविद्यया दीनम् आत्मानं मन्यमानः जातः अहं जाते ब्रह्मनिवर्ते तद् उपासनाश्रितः सन् एतत् समस्तपदं षष्ठी तत्पुरुष then second case तत्पुरुष प्रतिपत्से इत्येवम् इति एवं प्रतिपन्नः कृपाणः भवति यस्मात् अतो वक्ष्याम्यकर्पण्यमजाति समताङ्गतं यथा न जायते किञ्चित् जायमानं समन्ततः अतो वक्ष्याम्यकार्पण्यमजाति समताङ्गतिं गतं यथा न जायते किञ्चित् जायमानं समन्ततः अम्बयः अतः अकार्पण्यम् अजाति समताङ्गतं वक्ष्यामि समन्ततः जायमानं सत् यथा किञ्चित् न जायते तथा शृणु अतो वक्ष्यामि अकार्पण्यम् अकृपणभावम् अजं ब्रह्म अतः वक्ष्यामि अकार्पण्यम् अकृपणभावम् अजं ब्रह्म तद्धि कार्पण्यास्पदं यत्रान्योन्यत् पश्यत्यन्यत् शृणोत्यन्यद्विजानाति तदल्पं मर्त्यम् असत् वाचारम्भनं विकारो नामधेयम् इत्यादि श्रुतिभ्यः तत् हि कार्पण्य आस्पदं यत्र अन्यः अन्यत् पश्यति अन्यत् शृणोति अन्यत् विजानाति तत् अल्पम् मर्त्यम् असत् वाचारम्भनं विकारः नामधेयम् इति आदि श्रुतिभ्यः तद्विपरीतं सबाह्याभ्यन्तरमजमकार्पण्यम् भूमाख्यं ब्रह्मा यत् प्राप्य विद्याकृत सर्वकार्पण्यनिवृत्तिः तदकार्पण्यं वक्ष्यामीत्यर्थः तद् विपरीतं सबाह्य आभ्यन्तरम् अजम् अकार्पण्यं भूमम् आख्यं ब्रह्म यत् प्राप्य अविद्याकृता सर्वकारुपण्य निवृत्तिः
तत् अकार्पण्यं वक्ष्यामि इत्यर्थः। तदजाति अविद्यमाना जातिरस्य तत् अजाति अविद्यमाना जातिः अस्य समताङ्गतं सर्वसाम्यङ्गतं कस्मात् अवयववैषम्यभावात् समताङ्गतं सर्वसाम्यङ्गतं कस्मात् अवयववैषम्य अभावात् यद्धि सावयवं वस्तु तदवयववैषम्यं गच्छज्जायत इत्युच्यते। यत् हि सावयवं वस्तु तत् अवयववैषम्यं गच्छत् जायते इति उच्यते। यत् वस्तु तत् वैषम्यं गच्छत् जायते। इदं तु निरवयवत्वात् समताङ्गतम् इति न कैश्चित् अवयवैः स्फुटति। इदं तु निरवयवत्वात् समताङ्गतम् इति न कैश्चित् अवयवैः स्फुटति। अतः अजाति अकार्पण्यम् doesn't need पदच्छेद तो जाति जात्यकर्पण्यम् त्याकार्पण्यम् समन्ततः समन्तात् यथा न जायते किञ्चित् अल्पमपि न स्फुटति रज्जुसर्पवत् अविद्याकृतदृष्ट्या जायमानं येन प्रकारेण न जायते सर्वतः अजमेव ब्रह्म भवति तथा तं प्रकारं शृणु इत्यर्थः। समन्ततः समन्तात् यथा न जायते किञ्चित् अल्पमपि न स्फुटति रज्जुसर्पवत् अविद्याकृतदृष्ट्या जायमानं येन प्रकारेण न जायते यथा न जायते येन प्रकारेण न जायते सर्वतः अजमेव ब्रह्म भवति तथा तं प्रकारं शृणु इत्यर्थः। ओम